जब जीवन में अदृश्य विपत्तियां घेरने लगे, जब रातों की नींद, मन की शांति और घर की गति सब बाधित होने लगे, तो शरण लें उस शक्ति की जो स्वयं भगवान विष्णु की कृपा से प्रकट हुई है। विष्णु पुराण में वर्णित यह है नारायण रक्षा कवचम, एक दिव्य स्तोत्र जो शरीर, मन, गृह और कुल चारों ओर सुरक्षा का चक्र रचता है। यह कोई कल्पना नहीं, ऋषियों द्वारा अनुभूत एक मंत्रित कवच है, जिसे जपते ही साधक के चारों ओर सद्बुद्धि, तेज, यश और अशुभ से रक्षा की शक्ति प्रकट होती है। आज इसे श्रद्धा से सुने और अपने जीवन के हर क्षेत्र में विष्णु की सौम्य और शक्तिमान उपस्थिति का अनुभव करें। श्री नारायण रक्षा कवचम। नारायणं मम शिरः पातो लोकनाथो दयानिधिः, शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः, लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः, चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः, कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः, वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः, स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः, नाभौ दामोदरः पातो कटौ केशव एव च, ऊरो श्रीपतिः पातो जानुयुग्मं त्रिविक्रमः, पादयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः, दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी, योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः, सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः, सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः, संग्रामे विजयं दद्यात् संकटे तारको हरिः, गहने मार्गदुर्गेषु विषमेषु च रक्षकं, शयनं गमनं चैव भोजनं कर्म सत्वतः, सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः, इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः, सर्वत्र विजयी स्याच्च नारायण प्रसादतः। नारायणं मम शिरः पातो लोकनाथो दयानिधिः, शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः, लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः, चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः, कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः, वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः, स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः, नाभौ दामोदरः पातु कटौ केशव एव च, ऊरो श्रीपतिः पातु जानुयुग्मं त्रिविक्रमः, पादयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः, दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी, योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः, सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः, सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः, संग्रामे विजयं दद्यात् संकटे तारको हरिः, गहने मार्गदुर्गेषु विषमेषु च रक्षकं, शयनं गमनं चैव भोजनं कर्म सत्वतः, सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः,
इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायणप्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः। नाभौ दामोदरः पातु कटौ केशव एव च ऊरो श्रीपतिः पातु जानुयुग्मं त्रिविक्रमः। पादयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी। योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः। सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः। सङ्ग्रामे विजयं दद्यात् सङ्कटे तारको हरिः गहने मार्गदुर्गेषु विषमेषु च रक्षकं। शयनं गमनं चैव भोजनं कर्म सत्त्वतः सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायणप्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः। नाभौ दामोदरः पातु कटौ केशव एव च ऊरो श्रीपतिः पातु जानुयुग्मं त्रिविक्रमः। पादयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी। योगेश्वरः पृष्ठतः पातु मम सर्वत्र माधवः। सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः। सङ्ग्रामे विजयं दद्यात् सङ्कटे तारको हरिः गहने मार्गदुर्गेषु विषमेषु च रक्षकं। शयनं गमनं चैव भोजनं कर्म सत्त्वतः सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः। इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायणप्रसादतः। नारायणं मम शिरः पातु लोकनाथो दयानिधिः शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः। लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः। कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः स्कन्धयोरधो रमेशो
हृदये भक्तवत्सलः नाभौ दामोदरः पातो कटौ केशव एव च ऊरो श्रीपतिः पातो जानुयुग्मं त्रिविक्रमः पादयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी योगेश्वरः पृष्ठतः पातो मम सर्वत्र माधवः सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः संग्रामे विजयं दद्यात् संकटे तारको हरिः गहने मार्गदुर्गेषु विषमेषु च रक्षकं शयनं गमनं चैव भोजनं कर्म सत्वतः सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायणप्रसादतः नारायणं मम शिरः पातो लोकनाथो दयानिधिः शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः नाभौ दामोदरः पातो कटौ केशव एव च ऊरो श्रीपतिः पातो जानुयुग्मं त्रिविक्रमः पादयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी योगेश्वरः पृष्ठतः पातो मम सर्वत्र माधवः सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः संग्रामे विजयं दद्यात् संकटे तारको हरिः गहने मार्गदुर्गेषु विषमेषु च रक्षकं शयनं गमनं चैव भोजनं कर्म सत्वतः सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायणप्रसादतः नारायणं मम शिरः पातो लोकनाथो दयानिधिः शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः नाभौ दामोदरः पातो कटौ केशव एव च ऊरो श्रीपतिः पातो जानुयुग्मं त्रिविक्रमः पादयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी योगेश्वरः पृष्ठतः पातो मम सर्वत्र माधवः सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः संग्रामे विजयं दद्यात् संकटे तारको हरिः
गहने मार्गदुर्गेषु विषमेषु च रक्षकं शयनं गमनं चैव भोजनं कर्म सत्त्वतः सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायणप्रसादतः नारायणं मम शिरः पातो लोकनाथो दयानिधिः शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः नाभौ दामोदरः पातो कटौ केशव एव च ऊरो श्रीपतिः पातो जानुयुग्मं त्रिविक्रमः पादयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी योगेश्वरः पृष्ठतः पातो मम सर्वत्र माधवः सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः सङ्ग्रामे विजयं दद्यात् सङ्कटे तारको हरिः गहने मार्गदुर्गेषु विषमेषु च रक्षकं शयनं गमनं चैव भोजनं कर्म सत्त्वतः सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायणप्रसादतः नारायणं मम शिरः पातो लोकनाथो दयानिधिः शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः नाभौ दामोदरः पातो कटौ केशव एव च ऊरो श्रीपतिः पातो जानुयुग्मं त्रिविक्रमः पादयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी योगेश्वरः पृष्ठतः पातो मम सर्वत्र माधवः सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः सङ्ग्रामे विजयं दद्यात् सङ्कटे तारको हरिः गहने मार्गदुर्गेषु विषमेषु च रक्षकं शयनं गमनं चैव भोजनं कर्म सत्त्वतः सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायणप्रसादतः नारायणं मम शिरः पातो लोकनाथो दयानिधिः शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः चक्रपाणिः दृशोः पातु
माधवो मम नेत्रयोः कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः नाभौ दामोदरः पातो कटौ केशव एव च ऊरो श्रीपतिः पातो जानुयुग्मं त्रिविक्रमः पादयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी योगेश्वरः पृष्ठतः पातो मम सर्वत्र माधवः सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः संग्रामे विजयं दद्यात् संकटे तारको हरिः गहने मार्गदुर्गेषु विषमेषु च रक्षकं शयनं गमनं चैव भोजनं कर्म सत्वतः सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायणप्रसादतः नारायणं मम शिरः पातो लोकनाथो दयानिधिः शङ्खचक्रगदाहस्तः पातु मां परमेश्वरः लक्ष्मीकान्तो दृढं पातु भ्रुवोः मध्ये जनार्दनः चक्रपाणिः दृशोः पातु माधवो मम नेत्रयोः कर्णयोरपि गोविन्दो नासिकायां जगत्पतिः वदने विष्णुरव्यग्रः जिह्वायां जलशायिनः स्कन्धयोरधो रमेशो हृदये भक्तवत्सलः नाभौ दामोदरः पातो कटौ केशव एव च ऊरो श्रीपतिः पातो जानुयुग्मं त्रिविक्रमः पादयोर्नित्यगोविन्दो विष्णुः पातु सर्वतः दशदिक्प्रतियोगी मां पातु वैकुण्ठवासी योगेश्वरः पृष्ठतः पातो मम सर्वत्र माधवः सर्वदेवाधिपो विष्णुः सर्वपापापः प्रभुः सर्वशत्रुप्रशमनः पातु मां श्रीनरोत्तमः संग्रामे विजयं दद्यात् संकटे तारको हरिः गहने मार्गदुर्गेषु विषमेषु च रक्षकं शयनं गमनं चैव भोजनं कर्म सत्वतः सदा मे पातु नारायणः स्मृतिमात्रेण शाश्वतः इदं कवचमादित्ये शुद्धचित्तः पठेन्नरः सर्वत्र विजयी स्याच्च नारायणप्रसादतः श्रीनारायणरक्षाकवचं श्रीनारायणार्पणमस्तु।